मौलौ गंगा शशांकौ करचरणतले शीतलांगा भुजंगाः वामे भागे दयार्द्रा हिमगिरितनया चंदनं सर्वगात्रे इत्थं शीतं प्रभूतं तव कनकसभानाथवोढुं क्व शक्तिः चित्ते निर्वेदतप्ते यदि भवति न ते नित्यवासो मदीये गांगं वारि मनोहारि मुरारि चरणच्युतं त्रिपुरारि शिरश्चारि पापहारि पुनातु माम् श्रीमत्क्षीरतरङ्गिणी तटगते पुण्ये विरिञ्चेः पुरे नित्यं सन्निहितं किला कलयितुं क्षीराभिषेकादरं श्रीगारुत्मतवल्लिकासहचरं मार्गे सहायं नृणां श्रीमद्दीक्षितविप्रदैवतवरं संचिन्तये शङ्करम्। श्रीमदप्पय्य दीक्षितेन्द्रानुगृहीतं गंगाधराष्टकं स्तोत्रमधिकृत्य वक्ष्यामि। कः अस्य स्तोत्रस्य निर्माता, किमस्य स्तोत्रस्य वैशिष्ट्यम्, अस्य च स्तोत्रस्य विषयः कः इति ध्येयम्। इदमेव वक्तृवैलक्षण्यं, प्रबन्धवैलक्षण्यं, प्रतिपाद्यवैलक्षण्यम् इति त्रिविधमाहुः। अत्र प्रबन्धकर्ता, प्रमाता, परमेश्वरांशावतारभूताः नित्याग्निहोत्रिणः श्रीमदद्वैतविद्याचार्याः श्रीमदप्पय्यदीक्षितेन्द्राः। तद्रचितो ग्रन्थः गंगाधराष्टकम्। प्रतिपाद्यश्च भगवान् गंगाधरः। भगवतो गंगाधरस्य वैभवे ध्याते सति भजनीयस्य तस्य प्रमेयस्य तत्त्वं ज्ञायेत। गंगाधराष्टकस्य प्रबन्धस्य वैभवे ध्याते सति प्रबन्धवैलक्षण्यं ज्ञायेत। वक्तुर्वैभवे ध्याते सति प्रमातृवैलक्षण्यं च ज्ञायेत। अत्र वक्तृवैलक्षण्यमेवं भवति। विद्वद्गुरोर्विहितविश्वजिदध्वरस्य श्रीसर्वतोमुखमहाव्रतयाजिसूनोः श्रीरङ्गराजमखिनः श्रितचन्द्रमौलिः अस्त्यप्पदीक्षित इति प्रथितस्तनूजः इति। तदनन्तरं प्रबन्धवैलक्षण्यं वक्ष्यामि। दीक्षितेन्द्ररचितानि कानिचित् स्तोत्राणि तैरेव व्याख्यातानि, अन्यानि कानिचित् न तैर्व्याख्यातानि। तैः अव्याख्यातेषु अन्यतमं स्तोत्रं गंगाधराष्टकम्। श्रीदेवी माहात्म्य वराहपुराण हरिवंश भागवतादिप्रतिपन्न देवी महिमसंग्रहरूपेण यथा दुर्गाचन्द्रकलास्तुतिः तैः रचिता, यथा च आदित्यस्तोत्ररत्नं, ब्रह्मवैवर्त वायुलिंग विष्णुमत्स्यकूर्मवराहादित्यपुराणेषु, स्कान्दपुराणान्तर्गतायां द्वितीयायां सूतसंहितायां, महाभारते, तैत्तिरीय मैत्रायणीय तलवकारश्रुतिषु, गौतमयाज्ञवल्क्यस्मृत्योः, छान्दोग्य बृहदारण्यक तैत्तिरीयाणां च उपनिषत्सु प्रतिपन्नयोः सूर्यदेव परमेश्वर महिम्नोः संग्रहरूपेण रचितं। तथैव गंगाधराष्टकमपि भागवत शिवपुराणान्तर्गत वायवीय संहिता पद्मपुराण महाभारतान्तर्गत द्रोणपर्व रामायणेषु प्रतिपन्नस्य परमेश्वर महिम्नः संग्रहरूपेण रचितम्। त्रयाणामेषां स्तोत्राणाम् एते साधारणधर्माः भवन्ति। अर्थगौरवं भाषासारल्येन व्याविद्धं। वरदराजस्तवसदृशस्य अलङ्काराढ्यस्य स्तोत्रोत्तमस्य रचने दक्षतरेषु सत्स्वपि कुवलयानन्दचित्रमीमांसा वृत्तिवार्तिकसदृशानाम् अलङ्कारशास्त्रनिष्णातैः विद्वत्प्रवरैः शासस्यमानानां शास्त्रग्रन्थतल्लजानां रचने दक्षतरेषु सत्स्वपि न कमप्यलङ्कारं प्रयुञ्जतेऽत्र दीक्षितेन्द्राः। नानाशास्त्रेषु श्रेष्ठतमानां वादग्रन्थानां रचने दक्षतरेषु सत्स्वपि स्तोत्रग्रन्थप्रतिरूपकानां
ब्रह्मतर्कस्तव रामायणतात्पर्यसारसङ्ग्रहस्तोत्र भारततात्पर्यसारसङ्ग्रहस्तोत्र पञ्चरत्नस्तुतिशिखरिणीमाला सदृशानां वादग्रन्थानां रचने दक्षतरेषु सत्स्वपि न कमपि वादं प्रस्तुवन्त्यत्र दीक्षितेन्द्राः। अपीतकुचाम्बास्तव निग्रहाष्टकयोरिव स्वजीविते घटितानां घटनानाम् उल्लेखः क्वचिदपि न कृतः तैः एवं प्रबन्धवैलक्षण्यमुक्तम्। इदानीं प्रतिपाद्यवैलक्षण्यं वक्ष्यामि। गंगाधराष्टकम् इति अस्य स्तोत्रस्य दीक्षितेन्द्रैः कृता संज्ञा। मूर्तिविशेषविषयिणा अनेन स्तोत्रेण स्वशिरसि गंगां दधानः उमारमणः परमेश्वरः स्तुत्यते इति स्पष्टमेव। गंगाधराख्यम् एतत् शिवनाम। स्कान्दपुराणान्तर्गतायां पञ्चम्यां शाङ्कर्यां संहितायां गौरीनारायणसंवादे गौर्यै देव्यै भगवता नारायणेनोपदिष्टे शिवनामाष्टोत्तरशते निगदितम्। गंगाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः इति श्लोकः। तस्य शिवरहस्यम् इति व्याख्यानं श्रीनीलकण्ठदीक्षितैः रचितं। शिवनामैतत् एवं व्याख्यातं तैः। धरतीति धरः, गंगायाः धरः गंगाधरः। गंगाचात्र हैमवती कुटिलापरनामधेया ब्रह्मशापापादितजलभावा वामनपुराणप्रसिद्धा। यद्धारणाय भगीरथेन शिवः प्रसादितः। एतेन भक्तवश्यत्वम् इतरासाध्यकर्मकरत्वं च सूचितं। गंगाधारणस्य इतरासाध्यत्वं च आरण्यपर्वणि भगीरथं प्रति गंगावचनेन दर्शितं। करिष्यामि महाभाग वचस्ते नात्र संशयः वेगं तु मम दुर्धार्यं पतन्त्या गगनाच्युतं न क्षमस्त्रिषु लोकेषु कश्चित् धारयितुं नृप अन्यत्र विबुधश्रेष्ठात् नीलकण्ठान् महेश्वरात् इति। यथोक्तमस्मद्दीक्षितैश्च ब्रह्मतर्कस्तवे गंगाधृता न भवता शिवपावनीति नास्वादितो मधुर इत्यपि कालकूटः संरक्षणाय जगतां करुणातिरेकात् कर्मद्वयं कलितमेतदनन्यसाध्यम् इति। भगवच्छिरस्सम्बन्धात् पवित्रीभूतायाः गंगायाः माहात्म्यं बहुत्र गीयते पुराणेषु। अग्निपुराणे भगवतः अग्नेः वचनानि। गंगामाहात्म्यमाख्यास्ये सेव्या सा भुक्तिमुक्तिदा येषां मध्ये याति गंगा ते देशा पावनावराः गंगा तारयते चोभौ वंशौ नित्यं हि सेविता चान्द्रायणसहस्राच्च गंगाम्भः पानमुत्तमं गंगां मासं तु संसेव्य सर्वयज्ञफलं लभेत् सकलाघहरीदेवी स्वर्गलोकप्रदायिनी। यावदस्थि च गंगायां तावत् स्वर्गे सतिष्ठति अन्धादयस्तु तां सेव्य देवैर्गच्छन्ति तुल्यतां दर्शनात् स्पर्शनात् पानात् तथा गंगेति कीर्तनात् पुनाति पुण्यपुरुषान् शतशोऽथ सहस्रशः इति। नारदपुराणे च अहो गंगा जगद्धात्री स्नानपानादिभिर्जगत् पुनाति पावनीत्येषा इति। गायत्री छन्दसां माता माता लोकस्य जाह्नवी उभेते सर्वपापानां नाशकारणतां गते धर्मार्थकामरूपाणां फलरूपे निरञ्जने सर्वलोकानुग्रहार्थं प्रवर्तेते महोत्तमे इत्युक्तम्। महाभारते वनपर्वणि शिवस्य गंगाधारणवृत्तान्तः प्रस्तुतः। महाराजो भगीरथः कैलासं पर्वतं गत्वा तोषयामास शङ्करं गंगावतरणं राजन् अयाचत महीपतिः अगृह्णाच्च वरं तस्मात् गंगाया धारणे नृप एवमस्त्विति राजानं
भगवान् प्रत्यभाषत धारयिष्ये महाभाग गगनात् प्रच्युतां शिवां दिव्यां देवनदीं पुण्यां त्वत्कृते नृपसत्तम एवमुक्त्वा महाबाहो हिमवन्तमुपागमत् संवृतः पार्षदैर्घोरैः नानाप्रहरणोद्यतैः तत्र स्थित्वा नरश्रेष्ठं भगीरथमुवाचः प्रयाचस्व महाबाहो शैलराजसुतां नदीं पितॄणां पावनार्थं ते तामहं मनुजाधिप पतमानां सरिच्छ्रेष्ठां धारयिष्ये त्रिविष्टपात् एतच्छ्रुत्वा वचो राजा शर्वेण समुदाहृतं प्रयतः प्रणतो भूत्वा गंगां हि समचिन्तयत् ततः पुण्यजलारम्या राज्ञा समनुचिन्तिता ईशानं च स्थितं दृष्ट्वा गगनात् सहसाच्युता तां प्रच्युतामथो दृष्ट्वा देवाः सार्धं महर्षिभिः गन्धर्वोरगयक्षाश्च समाजग्मुर्दिदृक्षवः ततः पपात गगनात् गंगा हिमवतः सुता समुद्वान्त महावार्ता मीनग्राह समाकुला तां दधार हरो राजन् गंगां गगनमेखलां ललाटदेशे पतितां मालां मुक्तामयीमिव सा बभूव विसर्पन्ती त्रिधा राजन् समुद्रगा गंगाया धारणं कृत्वा हरो लोकनमस्कृतः इति। एवं क्षिप्रं मुक्तिप्रदां भगवतीं गंगां श्रीमच्छङ्करभगवत्पादाः एवं स्तुवन्ति ब्रह्माण्डं खण्डयन्ति हरशिरसि जटावल्लिमुल्लासयन्ति स्वर्लोकादापतन्ति कनकगिरिगुहा गण्डशैलात् स्खलन्ति क्षोणीपृष्ठे लुठन्ति दुरितचयचमू निर्भरं भर्त्सयन्ति पाथोधिं पूरयन्ति सुरनगरसरित् पावनीनः पुनातु इति। भगवदाज्ञया भूमौ प्रवहन्त्याः गंगायाः अंशः तदीये मूर्ध्न्येव नित्यं वसति तज्जले मज्जद्भ्यः नितरां प्रसीदेत् भगवान् इत्युक्तं शिवरहस्ये। आचन्द्रार्कं वहन्ती त्वं लोकं प्लवयमाशुचः एकांशेन वसात्रैव मन्मूर्ध्नि कृतकेतना तेन गंगाधरो नाम्ना भविष्यामि सरिद्वरे स्नातानां त्वयि सारूप्यं मम दास्यां यसंशयम् इत्युक्ता शशिशेखरेण जगतां सम्पावने सा सरित् शम्भोर्मूर्ध्नि सदैव वासमकरोत् इति। तस्मादेव कपर्दीति व्योमकेश इति च आभ्यां नामभ्यां विख्यायते भगवान्। कपरः गंगाप्रवाहः तं ददाति भगीरथाय इति कपर्दः जटानां ग्रन्थिविशेषः। कपर्दः अस्य अस्ति इति कपर्दी। गंगाधारणसमये व्योमवत् विशालः जटावलयरूपः केशः अस्य अस्ति इति व्योमकेशः। स्तुतोऽयं गंगाधरमूर्तिः सुन्दरमूर्तिस्वामिभिः द्राविडीषु गीतासु पंड भगीरथन वेंड आर्तवंदिळियं पुनर्गंगै नंगैयाळै निन् जटैमिसै करंद तीर्थने निன்றन तिरुवडियडैंदेन सेळुम्बळिल तिरुप्पुंगूरुळाने इति। पंड पुरा भगीरथन वेंड भगीरथस्य अभ्यर्थनेन इत्यर्थः। आर्तवंदिळियं पुनर्गंगै नंगैयाळै आर्त इच्छया वंदिळियुम् अवतरत् पुनल जलं यस्याः सा आर्तवंदिळियुं पुनल सा च सा गंगै नंगैयाळ। नंगैयाळ नाम योषित गंगा इति योषित नंगैयाळ गंगै नंगैयाळ ताम् आर्तवंदिळियुं पुनर्गंगै नंगैयाळै निन् जटैमिसै करंद तीर्थने निன்றन तव तिरुवडियडैंदेन पदकमलं शरणमागतोऽस्मि। तिरुप्पुंगूरुळाने नाम तिरुप्पुंगूरिति चिदंबरात् समीपे किञ्चित् क्षेत्रं वर्तते। तत् क्षेत्रस्थितं भगवन्तं स्तुवन्ति सुन्दरमूर्तिस्वामिनः। आर्तत्राणपरायणस्य भगवान् गंगाधरो मे गतिः इति
स्तोत्रस्यास्य एकैकस्यापि श्लोकस्य चतुर्थः पादः। आर्तत्राणपरायणः। आर्ताः आध्यात्मिकाधिदैविकाधिभौतिकरूपेण येन केनचित् व्यसनेन पीडिताः तेषां संरक्षणम् आर्तत्राणम्। तस्मिन् परायणम् आसक्तिः यस्य सः। अनेन भगवतः भक्तवश्यत्वं सूचितम्। भगवान् निग्रहानुग्रहशक्तः। शिवतत्त्वरहस्ये नामैतत् इत्थं व्याख्यातं नीलकण्ठदीक्षितैः। ऐश्वर्यस्य समग्रस्य वीर्यस्य यशसश्रियः ज्ञानवैराग्ययोश्चैव षण्णां भग इतीरणा इति विष्णुपुराणवचनात् ऐश्वर्यादिगुणषट्कं भगः तद्वान् भगवान्। तत्र समग्रमैश्वर्यं नाम सर्वविषयकमैश्वर्यं। तच्च ध्येयः सर्वैश्वर्यसम्पन्नः सर्वेश्वरः शम्भुराकाशमध्ये इति। भूयसृष्ट्वा पतयस्त्वथेशः सर्वाधिपत्यं कुरुते महात्मा तमीश्वराणां परमं महेश्वरम् इत्यादि श्रुतिसिद्धं वीर्यं पराक्रमः। शरभभैरववीरभद्राद्यवतारप्रसिद्धः। स च नवा ओजीयो रुद्रत्वदस्ति इति क्षयद्वीराय प्रभरामहेमतिम् इत्यादि श्रुतिसिद्धः। यशः सर्वजनस्तुत्यत्वं। तच्च नमश्लोकाय चावसान्याय च विदामदेवं भुवनेशमीड्यं तस्य नाम महद्यशः इत्यादि श्रुतिभिः। यं विष्णुरिन्द्रशम्भुश्च ब्रह्मालोकपितामहः स्तुवन्ति विविधैस्तोत्रैः देवदेवं महेश्वरं तमर्चयन्ति ये शश्वत् दुर्गाण्यतितरन्ति ते इत्यादि भारतवचनैश्च प्रसिद्धम्। श्रीः अम्बिकैव श्रियं लक्ष्मीमौपलामम्बिकां गाम् इति श्रुतेः। तद्वत्त्वं च उमासहायं परमेश्वरं प्रभुम् इत्यादि श्रुतिसिद्धं। ज्ञानं सर्वविषयकं। तच्च यः सर्वज्ञः सर्ववित् स विश्वकृद्विश्वविदात्मयोनिः इत्यादि श्रुतिसिद्धम्। वैराग्यं सर्वत्र निस्पृहता। तच्च सर्वत्र औदासीन्यप्रतिपादिकाभिः न तस्य कार्यं करणं न विद्यते इत्यादि श्रुतिभिः। ज्ञानं विरागतैश्वर्यं तपःसत्यं क्षमाधृतिः स्रष्टृत्वमात्मसम्बोधः ह्यधिष्ठातृत्वमेव च अव्ययानि दशैतानि नित्यं तिष्ठन्ति शङ्करे इति स्मृतिभिश्च सिद्धम् इति। सः भगवान् इत्यनेन तस्य इतरासाध्यकर्मकरत्वं सूचितं। गतिः गन्तव्या परा देवता मे गतिः इति इमे पदे दीक्षितेन्द्राणामेव वचोभिः व्याकरोमि। तद्दासभूतैः सर्वैरस्माभिः अनन्यशरणतया तमेव प्रतिपद्य तदनुज्ञया तदाराधनरूपाण्येव सर्वाणि कर्माणि कर्तव्यानीत्यवबुध्य तथैव तं प्रपद्य तदाराधनरूपाण्येव सर्वाणि कर्माणि अस्माभिरनुष्ठेयानि इति पूर्वोत्तरमीमांसावादनक्षत्रमालायां गौरोहमित्यादि प्रतीत्यविषयत्वशङ्कानिरासार्थान्तर्यामिशक्तिवादे पञ्चम्यां कक्ष्यायाम् उक्तम्। गङ्गाधराष्टकस्य श्लोकानां सर्वेषामपि आद्येषु त्रिषु पादेषु येन केनचिद् रूपेण आपन्नाम् आर्तिमापद्यमानाः ये केचित् भक्ताः तत्तदार्तिनाशार्थं भगवन्तं तं शरणीकृत्य सौख्यमापुः इति निगदितम्। इह जन्मनि जन्मान्तरे च शास्त्रतः गुरुतश्च भगवत्तत्त्वं शृण्वन्तः शुद्धात्मानः सगुणमीश्वरं सर्वार्थदं प्रपद्यन्ते ते च भगवद्भजनपराः सुकृतिनः
चतुर्विधाः प्रोक्ताः। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ इति। अनेन स्तोत्रेण पूर्वोत्तरमीमांसावादनक्षत्रमालायां गौरोहमित्यादि प्रतीत्य विषयत्वशङ्कानिराशार्थान्तर्यामिशक्तिवादे सप्तम्यां कक्ष्यायां दीक्षितेन्द्रोक्तरीत्या शरणागतिरूपायाः प्रपत्तेः मुक्तिरेव फलं न भवति इति स्फुटमवगम्यते। शास्त्राचार्योपदेशसंस्कृतस्वस्वप्रज्ञानुरूपेण तत्तत्फलार्थिनः जनाः ज्ञानयोगेन वा कर्मयोगेन वा अन्यथा वा येन केन प्रकारेण भगवन्तमुपासते तत्तत्साधननिष्ठांस्तान् उपासकान् तथैव तत्तत्फलप्रदानार्थं प्रत्यक्षीभूय अनुगृह्णाति। यादृशी भावना यस्य सिद्धिर्भवति तादृशी इति नियमात् स्वस्वप्रज्ञाबलेन परिगृहीतवस्तूपासनानुरूपेणैव शरणागतेः फलं सिद्ध्यतीति भावः। तत्र शिवपुराणान्तर्गतायां शतरुद्रसंहितायां भगवान् इत्थं प्रतिजानीते। गतो मच्छरणं यस्तु तस्य दुःखं क्षयं गतं मत्प्रियशरणापन्नः प्राणेभ्योऽपि न संशयः इति। गंगाधराष्टकस्य प्रथमे श्लोके समुद्रमथनसमये हालाहलविषप्रसरणरूपाम् आर्तिमापद्यमानानां ब्रह्मादिदेवानाम् आर्तिहन्तारं तद्विशासिनं भगवन्तं नीलकण्ठं स्तुवन्ति दीक्षितेन्द्राः। द्वितीये श्लोके पित्रोः दारिद्र्यवशात् पेयक्षीरालाभरूपाम् आर्तिमापद्यमानस्य व्याघ्रपादसूनोः उपमन्योरार्तिहन्तारं तदिष्टप्रदं भगवन्तम्। तृतीये श्लोके प्रथमद्वितीयाभ्यां पादाभ्यां यमदेवतर्जनरूपाम् आर्तिमापद्यमानस्य मार्कण्डेयस्य मुनेः आर्तिहन्तारं मृत्युञ्जयम्। तृतीयेन पादेन दैत्यानां बलपराक्रमवर्धनरूपाम् आर्तिमापद्यमानस्य भगवतो नारायणस्य चार्तिहन्तारं तस्य विजयप्राप्त्यर्थं तस्मै सुदर्शनचक्रं ददत्तं भगवन्तं हरीश्वरम्। चतुर्थे श्लोके स्वपुत्रस्य अभिमन्योः मृत्युरूपाम् आर्तिमापद्यमानस्य अर्जुनस्य आर्तिहन्तारं भारतयुद्धे तस्य विजयप्राप्त्यर्थं तस्मै पाशुपताख्यमस्त्रं ददतम्। पंचमे स्वबान्धवैः शिवालये भगवदर्चापूजाकैङ्कर्यहरणरूपाम् आर्तिमापद्यमानस्य द्रविडेषु जातस्य कस्यचित् ब्राह्मणवटोः आर्तिहन्तारं तिरुविरिञ्चिपुरक्षेत्रस्थितं भगवन्तं मार्गसहायम्। षष्ठे त्रिपुरासुरतर्जनरूपाम् आर्तिमापद्यमानानाम् इन्द्रादिदेवानाम् आर्तिहन्तारं त्रिपुरघ्नम्। सप्तमे श्लोके दीक्षितेन्द्राणाम् आशयः न स्फुटमवगम्यते। श्रौतस्मार्ताद्वैदिकपथात् पतनरूपाम् आर्तिमापद्यमानस्य कस्य भक्तस्य आर्तिम् अपराधक्षमापनेन भगवान् जघान इत्यन्वेष्टव्यम्। अष्टमे श्लोके गंगास्रावसंरोधनरूपाम् आर्तिमापद्यमानस्य भगीरथस्य आर्तिहन्तारं गंगाधरं च देवं स्तुवन्ति दीक्षितेन्द्राः। कस्मिन् समये स्तोत्रमेतत् दीक्षितेन्द्रैः रचितम् इति किञ्चित् वक्तुमिच्छामि। वेलूर्पुरे चिन्नबोम्मनायकराजस्य सभाध्यक्षताम् अङ्गीकृत्य निवसन्तः आसन् दीक्षितेन्द्राः। तदानीं राज्ञः सदसि नीलकण्ठशब्दार्थविचारः प्रावर्तिष्ट। तत्रोच्यते के वि सुब्रह्मण्यशास्त्रिभिः श्रीमदप्पय्य दीक्षितेन्द्रविजये चतुर्थे तरङ्गे। तदा दीक्षितेन्द्राः कालकूटोपद्रुतसकलनिलिम्पशरणीकृतस्य सदाशिवस्य विभूतिप्रतिपादकं
भागवतश्लोकं वाङ्मुखपुरःसरं न्यरूपयन् तदुग्रवेगं दिशि दिश्युपर्यधो विसर्पदुत्सर्पदसह्यवीर्यं भीताः प्रजा दुद्रुवुरङ्गसेश्वराः अरक्ष्यमाणाः शरणं सदाशिवम् इति। अयं श्लोकः श्रीमद्भागवतस्य 8मे स्कन्धे 7मेऽध्याये उक्तः। पूर्वोत्तरमीमांसावादनक्षत्रमालायां गौरोहमित्यादि प्रतीत्यविषयत्वशङ्कानिरासार्थान्तर्यामि शक्तिवादे 7म्यां कक्ष्यायाम् अयं श्लोकः दीक्षितेन्द्रैः आम्नातः। त्रिमूर्त्युत्तीर्ण निस्त्रैगुण्य शिवाभिधान परब्रह्मरूप परमात्मतत्त्वतया तस्य कैलासवासिनः श्रीकण्ठस्य रुद्रस्य शिवविभूतिविशेषस्य प्रजापतिभिः कृते स्तोत्रे कालकूटसंहरणमिदं ब्रह्मादीनामप्यसाध्यम्, अतः त्वदेकशरणाः वयमागताः इति ज्ञापयितुमुक्तमिति। किञ्च न ते गिरित्राखिललोकपाल विरिञ्चिवैकुण्ठसुरेन्द्रगम्यं ज्योतिःपरं यत्र रजस्तमश्च सत्त्वन्न यत् ब्रह्मनिरस्तभेदम् इति। अत्र हि गुणविशेषोपाधिकब्रह्मविष्णुरुद्रभेदरहितं तत्समष्टिरूपं परमशिवात्मकमुच्यते। श्रुतिश्च नमो नीलग्रीवाय च शितिकण्ठाय च इत्यपरं च देवी भागवते ग्रीवां जग्राहजननी लोकानां हितमिच्छति नीलग्रीवा तदा जाता नीलग्रीवस्ततोऽभवत् इति। तदा वैष्णवाग्रणीः ताताचार्यः स्वधापितविषतीर्थपानेनापि स्वस्थांस्तान् दीक्षितेन्द्रान् अवगच्छन्नपि दैवचोदितः सोपहासमेवमाह। भो नीलकण्ठोपासकाः, कालकूटभक्षणेनापि सुखितः भूतेशः यदि सर्वदेवतामूर्धन्यः तर्हि तत्पारम्यनिरूपणपराणां भवतामपि तथाचरणं किमु सुशकम् इति। तदवहेलनवचनमपि बहुमानयन्तस्ते मखीन्द्राः तदनुक्षणमेव कः संशयः इति प्रत्याहुः। सद्य एव स ताताचार्यः सज्जितपूर्वं गरं सदसि समानिनाय। तदा दीक्षितेन्द्राः वारयन्तमपि नरेन्द्रं समाधाय करतलेन तदानीतं गरलमादाय शिवमन्तर्निध्याय रसखण्डं बालक इव जग्ध्वा शिवमहिमकलिकास्तवादीन् कांश्चन ग्रन्थान् जग्रन्थुः। अथ सर्वेऽपि नूनमेते लोकानुग्रहायावतीर्णाः नीलकण्ठ एव इति मन्वानाः विसिष्मिरे। अत्र आदिशब्देन शिखरिणीमाला ब्रह्मतर्कस्तवः पञ्चरत्नस्तुतिः निग्रहाष्टकं च एते स्तोत्रग्रन्थाः ग्राह्याः इति मम ऊहः। अनेन भाषणमिदं समापयामि। हर नमः पार्वतीपतये, हर हर महादेव।